नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रे योगविषयचिन्तामेव अहं करोमि। अत्र योगविषये च त्रिग्रहयोगविषयः एव चर्चां नयामि च। अत्र त्रिग्रहयोगस्य अन्तिमः श्लोकः अहमत्र विशदीकरिष्यामि। अत्र त्रिग्रहयोगकर्तारः ग्रहाः के भवन्ति? आचार्यग्रहौ देवाचार्य असुराचार्य ग्रहौ गुरु शुक्रौ पुनः पापग्रहः शनिश्च भवति। तेषां संयोगाद् जातः नरः कीदृशः भवति? सः सद्गुणसम्पन्नः भवति, अतः सः मूर्खः भवति इति श्लोकात् अस्मात् अवगन्तुं शक्यते। अत्र भयस्य आवश्यकता नास्ति। अत्र द्वौ शुभग्रहौ एकः पापग्रहश्च येषां योगाद् सुयोगादेव जातः नरः सुयोगजातः भवति। आदावेव अहं श्लोकं पठामि, भवन्तः शृण्वन्तु। न्यूनकुलजातोऽपि च भवति नरो भूपतिर्विपुलकीर्तिः गुरुभार्गवरविपुत्रैः एकस्थैः शीलसम्पन्नः। अतः श्लोकस्य व्याख्यानमहं करोमि। अत्र योगेस्मिन् जातः नरः कीदृशः भवति? शीलसम्पन्नः भवति। सः शीलैः सम्पन्नः नरः भवति। अत्र गुरुभार्गवरविपुत्रैः एकस्थैः जातः। एके तिष्ठति इति एकस्थः, एकराशौ तिष्ठन्ति ते ग्रहाः गुरुभार्गवरविपुत्रैः सहितैः। गुरुः इत्यस्य देवाचार्यः भवति, भार्गवः इत्यस्य भृगोः गोत्रापत्यं पुमान् भार्गवः शुक्रः, रविपुत्रः रवेः पुत्रः सूर्यपुत्रः शनीश्वरः। तेषां संयोगाद् जातः नरः शीलसम्पन्नः भवति। सः शीलैः सम्पन्नः भवति, सः सशीलस्वभावयुक्तः भवति इत्यर्थः। पुनः सः नरः न्यूनकुलजातः अपि सः भूपतिः भवति। सः नीचकुलजातः, उन्नतकुले न, अस्य जन्म अधस्थितवर्गादेव। न्यूनकुलजातः अधस्थितजातः सः भवति। पुरातनकाले शूद्रादिविभागेषु आगतः नरः भवति, तथापि सः नरः भूपतिः भवति। भुवं पादि इति भूपतिः। सः राजा भवति अथवा राजतुल्यः भवति। समस्तमेखलासु अस्य कर्मविभागः कः? तस्मिन् विभागे सः राजतुल्यः राजा वा भवति। अहं कैरळीव्याख्याने मलयाळव्याख्याने अहं सूचितवान् खलु। उदाहरणत्वेन मलबार् ज्वेलरी इति वज्र आभरण निर्माणसङ्घः MB अहम्मद् इति नाम्ना विख्यातः। सः राजा भवति, राजतुल्यः भवति आभरणमेखलायां। जोय् आलुक्कस् आभरणमेखलायां सः राजा भवति अथवा राजतुल्यः भवति। तादृशरीत्या अस्मिन् योगे जातः नरः अपि सस्य कर्ममेखला का भवति इति राष्ट्रसेवनं भवति, तस्य राष्ट्रसेवनमेखलायाम्। अतः आभरणमेखलासु भवति चेत् तस्यां मेखलायां सः राजा अथवा राजतुल्यः भवति। मम मेखलायां, ज्योतिषमेखलायाम् अथवा वास्तुमेखलायां, न्यूमरोलजि मेखलायां, रत्नशास्त्रमेखलायाम् अहं राजा अथवा राजतुल्यः भवामि। मम प्रवर्तनद्वारा अहं राजा अथवा राजतुल्यः भवति। यतः अहं सर्वासु अपि मेखलासु सञ्चरन्नेव वर्तते। समीचीनरीत्या अस्य प्राधान्यं, ग्रहाणां प्राधान्यं सम्यक् रीत्या विजानीय एव अहं भवतः पुरतः अत्र उपविशामि, अहं पठामि। अथवा वास्तुविद्यायां, चैनीस् फेङ्ग्शू विद्यायाम् अथवा रत्नशास्त्रविषये
अथवा रुद्राक्षविषये अथवा न्यूमरालजि विषये यस्मिन् विषये तस्मिन् विषये अपि मम अगाधः पाण्डित्यं कठिनाध्वानात् अहं सम्पादितवान्। अतः एव मम मेखलायाम् ईदृशमेखलायाम् अहं राजा अथवा राजतुल्यः भवति इति साभिमानं भवत्पुरतः अहं वदामि। मम ज्योतिषविषये अहं 19 राष्ट्राणि अहं सन्दर्शितवान् च। भवन्तः अर्थं सम्यक् विजानन्ति इत्यहं मन्ये। न्यूनकुले जातोऽपि सः नरः भूपतिः भवति, पुनः सः विपुलकीर्तिः भवति। विपुला कीर्तिः यस्य सः विपुलकीर्तिः। अस्य कीर्तेः वैपुल्यमस्ति, सः विशालकीर्तियुक्तः भवति। ईदृशरीत्या अस्य परिज्ञानेन अथवा अस्य धनेन जनाः तं कीर्तिमन्तम् इति मुद्रां जनाः ददति इत्यर्थः। धन्यवादः।